नमस्ते वार्ता संस्कृतं प्रति स्वागतम्। इयमत्र अश्युति आदौ प्रमुखाः वार्ताः। News headlines brought to you by Happy Jacks. Happy keeps everybody happy. again. मिजोरम देशे विकासद्वारम् उद्घाट्य प्रधानमन्त्री इतिहासवत् बैराबी सेरेङ्ग् रेल मार्गं राष्ट्रस्य वैज्ञानिकता वैश्विकीरीत्या साक्षात्कारम् अवाप्तमिति प्रधानमन्त्री। मणिपुरदेशेऽपि प्रौढोज्ज्वलरीत्या स्वागतसत्कारः 50,800 कोटि रूप्यकाणां परियोजनायै शुभप्रारम्भणम्। संयुक्त राष्ट्रसंघस्य प्रतिनिधिमेलने लज्जाम् अवाप्य पाकिस्तान राष्ट्रं पाक् प्रतिनिधि मौनं कारयित्वा संयुक्तराष्ट्रसंघस्य वाच् एक्सिक्यूटिव् कार्यनिदेशकः वर्षेभ्यः आतङ्कतायाः प्रायोजकत्वं करोति पाकिस्तान् इति विमर्शः। मौनं भजित्वा पाकिस्तानः राष्ट्रव्यापकरीत्या मतदातॄणाम् आवलिपरिष्काराय निर्वाचन आयोगः निर्देशमदाद। राज्यस्थ सीईओ जनेभ्यः एतदनु केन्द्रनिर्वाचनायोगस्य निर्देशः। औपचारिकप्रक्रमादीन् वर्षे अस्मिन्नेव पूर्णं कर्तव्यमिति निर्देशः। गासा राष्ट्रे हमासं न अपेक्षितमिति भारतं स्वमतं व्यक्तीकरोत्। स्वतन्त्र पलस्तीन् इति राष्ट्रस्य कार्यान्वयनाय आनुकूलतां प्रदर्शयितुं संयुक्तराष्ट्रस्य संघे 40% राष्ट्राणि आनुकूलतां प्रदर्शितवन्तः। वादो अयं विरुद्धं कृत्वा अमेरिका इस्रायेल् च। उच्चन्यायालय निर्देशं निराकरणं कृत्वा देवस्वं विभागः वैश्विकीरीत्या अय्यप्प संगमम् इति कार्यक्रमस्य कार्यकरणदिने शबरिमला वर्चुवल् क्यू स्लोट् न्यूनम् अकारयत्। तस्मिन् दिने दर्शनं 10,000 जनेभ्यः केवलं भविष्यति इति सूचना। सर्वकारीयनिर्देशं विषयसम्बन्धी शपथलङ्घनं भवति इति MT रमेश अवदत्। वार्ताः विस्तरेण। राष्ट्रस्य अतिशीघ्र रेल इति ख्याति इतः परं नमो भारताय भविष्यति। वन्दे भारतम् अतिक्रम्य भवति नमो भारतस्य ख्यातिप्राप्ति। होरापरिधौ 60,100 किलोमीटर् शीघ्रतायामेव रेलयानस्य गमनं। विशदांशान् प्रति मेरठ रीजनल റാപ്പിഡ് ട്രാൻസിറ്റ് വ്യവസ്ഥയാः 55 മഹാനല്ലദൂരം അതിവേഗം സഞ്ചരति नमो भारत। पूर्वदेहलीस्थ न्यू अशोक नगरात् उत्तरप्रदेशस्य मेरठ सौत् पर्यन्तं 6 यानकक्षाः वर्तमानाः 30 नमो भारत रेलयानानि सेवनं कुर्वन्ति। प्रति रेलपतनात् 15 निमेषाणां समयक्रमे रेलयानानि सेवनं कुर्वन्ति। केचन पतनेषु 60% महानल्लदूरवेगताम् अवाप्नोत् नमो भारत। 80.15 महानल्लदूरपरिधौ मार्गार्पणम् अविलम्बं करिष्यतीति नेशनल कैपिटल रीजनल ट्रांसपोर्ट कॉर्पोरेशन लिमिटेड विज्ञापयत्। अतिवेगं सञ्चरन् नमो भारताय आहत्य 16 निस्थानकानि भविष्यन्ति। 16-द्विसहस्रे सेवनं प्रारब्धं गतिमन् एक्स्प्रेस् आसीत् भारतस्य प्रथम अतिवेगलोहपथयानं। हस्रत् निसामुद्दीनात् आग्रापर्यन्तं प्रतिहोरायां 60 महानल्लदूरं सञ्चरति स्म। अयं वन्दे भारत लोहपथयानानि च समानवेगतायां सेवनानि प्रारब्धानि सन्ति। किन्तु 24-द्विसहस्रतमवर्षस्य जून् मासात् 30 महानल्लदूरपरिधिं निश्चिनोत्। वार्तादलं जनम्। प्रधानमन्त्री नरेन्द्रमोदिनः कृते मणिपुरदेशे प्रौढोज्ज्वलरीत्या स्वागतसत्कारः। छुराचन्द्पुरं समागतः प्रधानमन्त्री 300,700 कोटि विकासयुक्तपरियोजनानां प्रारम्भणं कृतं। तत्र शान्तिः प्रगतिः तथा विकासः च मणिपुराय अपेक्षितं भवति इति प्रधानमन्त्री अवदत्। केन्द्रसर्वकारस्य जनक्षेमकार्याणां गुणभोक्तृजनाः सन्ति।
सामान्यतया मणिपुरस्थजनाः अतः सामान्यजनैः साकं सदा भविष्यति इति प्रधानमन्त्री अब्रवीत्। येषां वसतिं विनष्टं जातं तेभ्यः 7,000-पर्यन्तं गृहाणि निर्मितानि सन्ति। परियोजनानुसारं 23-उत्तर-द्विसहस्रतमवर्षस्य गोत्रसङ्घर्षस्य प्रभवकेन्द्रमासीत् वास्तविकतया चुराचन्द्पुर। वार्तांशान् प्रति के लिए विस्थापितों को जल्द से जल्द उचित स्थान पर बसाने के लिए, शांति की स्थापना के लिए भारत सरकार यहां मणिपुर सरकार का ऐसे ही सहयोग करती रहेगी। मिजोरामस्थ स्वप्न आविष्कारः वास्तविकतां प्रति। देशे अस्मिन् प्रथम रेलमार्गम् उद्घाटनम् अकरोत् प्रधानमन्त्री। उत्तरपूर्वराज्याणां विकासाय इतिहासवत् तिष्ठति मार्गोऽयम् इत्यत्र नास्ति सन्देहः। मिजोराम देशं भारतीय रेल शृङ्खलायां बन्धिता 70,800,कोटिरूप्यकाणां बैराबी सेरांग रेलपथि एव अनेन याथार्थ्यम् अकरोत् प्रधानमन्त्री। is playing an important role in India's development journey. Friends, this is a historic day for the nation, particularly for the people of Mizoram. From today, will be on India's railway map. गासा राष्ट्रे हमासं नापेक्षितमिति भारतं सुमतं व्यक्तीकरोत्। स्वतन्त्र पलस्तीनिति राष्ट्रस्य कार्य अन्वयनाय आनुकूलतां प्रदर्शितुं संयुक्तराष्ट्रस्य सङ्घे 40% राष्ट्राणि तस्य मतं व्यक्तीकृतवन्तः। वादोऽयं विरुद्धं कृत्वा अमेरिका इस्रायेल् च तिष्ठतः। हमासस्य स्वाधीनं निवारणं करणीयमिति कार्यसूची व्यक्तेति, किन्तु UN प्रमेयं हमासाय अनुकूलं भविष्यति इत्यस्ति इस्रायेल् चिन्तनं। UN सार्वजनिकसभायां चर्चिता कार्यसूची 40% राष्ट्राणि अनुकूलयन्तानि। भारतं विषयम् अनुकूलयति चेदपि आतङ्कतां विरोधयति इति नयं प्रख्यापयति 10 राष्ट्राणि विरोधं प्रकटितवन्तः। 12 राष्ट्राणि अभिप्रायं विना दूरम् अपालयन्। फ्रान्स्, ब्रिटन्, कानडादि राष्ट्राणि UN जनरल् असेम्ब्ली मध्ये पलस्तीनम् अङ्गीकुर्वन्ति। हमासं पूर्णतया गासायाः निवारणं कृत्वा स्वतन्त्रप्रशासनव्यवस्था कुर्यात् इत्यस्ति इस्रायेलस्य वादम्। वेस्ट् बाङ्क् प्रदेशस्य प्रशासनकाराणां पक्षे गासायाः नियन्त्रणं नोपप्रदेयुः इत्यपि वादयति इस्रायेल्। राष्ट्रान्तरीयवार्तादलं जनम्। भारताय तथा चीनराष्ट्राय च 100% अधितारिफ् प्रदातव्यमिति G7 राष्ट्रसदस्यानां सविधौ अमेरिका निदेशमदात्। पूर्वं यूरोपियन् यूनियन् पक्षाय अपि समाननिर्देशम् अमेरिका पक्षात् दत्तमासीत्। रष्या राष्ट्रात् शिलाजवस्तूनाम् आनयनं भवति अमेरिकायाः विरुद्धनिर्देशात् पृष्टौ। भारतोपरि अधिकपण्यकरविधानाय यूरोपियन् यूनियन् राष्ट्रान् निरदिशत् ट्रम्प। पश्चात् G7 राष्ट्रेभ्यः च समान आवश्यम् उन्नायति। 100% पण्यकरं विधातुमस्ति निदेशम्। रूसीराष्ट्रात् भारतस्य तैलक्रीणनं युक्रेन् युद्धाय प्रोत्साहनं वर्धयति इत्यस्ति अमेरिकीयवादम्। रूसीराष्ट्रात् तैलं क्रीणाति इत्यतः 25% अधिकपण्यकरं विधत्ता अमेरिका। पूर्वं निश्चितपण्यकरेण साकं 50% भारतोपरि अमेरिकया विधत्तम्। करविधानसाहचर्ये अस्मिन् रूसी भारताय प्रदीयन् तैलमूल्ये प्रति अर्धकारिणे 3-4 $पर्यन्तं शुल्कन्यूनता प्रकल्पिता। युक्रेन् युद्धसमाप्तये रूसीं प्रति सम्मर्दकरणाय अस्ति पण्यकरविधानं निरदिशत, किन्तु यूरोपियन् यूनियन् राष्ट्राणि विषये तूष्णीम् अपालयन्। राष्ट्रान्तरीयवार्तादलं जनम्। शबरीशस्य शबरिमल संरक्षणसङ्गमे भागं वहिष्यतीति मलयरयपक्षस्य सामाजिक नेतारः राज्यस्थ सर्वकारस्य पक्षात् कार्यक्रमाय क्षणपत्रं न प्राप्तमिति सामाजिकनेतारः अवोचन्। राज्य राजधान्यां 20 दिनाङ्के अस्य भागतया विश्वाससंरक्षणसङ्गमं प्रचलिष्यति। RK पुरम् अय्यप्पमन्दिरे भागं गृहीतुं सहस्राः सन्ति।
वार्ता संस्कृतमत्र सम्पद्यते। अग्रिमवार्ता संस्कृतं श्वः सायं 5:15 भविष्यति। अधिकवार्तानां दृश्यानां कृते जनम् tv.com सन्दृश्यतां। शुभं भूयात्।